श्री सूर्यमाला स्तोत्र विनियोगः। ॐ अस्य श्री सूर्यमाला स्तोत्र महामन्त्रस्य भगवान् वसिष्ठ ऋषिः, अनुष्टुप् छन्दः, श्री सूर्यनारायणो देवता, ह्रां बीजं, ह्रीं शक्तिः, ह्रूं कीलकं। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः हृदयन्यासः। ॐ ह्रां अघोर श्री सूर्यनारायणाय अङ्गुष्ठाभ्यां नमः, हृदयाय नमः। ॐ ह्रीं चतुर्वेदपारायणाय तर्जनीभ्यां नमः, शिरसे स्वाहा। ॐ ह्रूं उग्रभयङ्कराय मध्यमाभ्यां नमः, शिखायै वषट्। ॐ ह्रीं श्री सूर्यनारायणाय अनामिकाभ्यां नमः, कवचाय हुं। ॐ ह्रौं कौपीनमौञ्जीधराय कनिष्ठिकाभ्यां नमः, नेत्रत्रयाय वषट्। ॐ ह्रः सहस्रकिरणाय करतलकरपृष्ठाभ्यां नमः, अस्त्राय फट्। भूर्भुवस्वरोमीति दिग्बन्धः। ध्यान। हरितहयरथं दिवाकरं कनकमयाम्बुजरेणुवञ्जरं प्रतिदिनमुदये नवं नवं शरणमुपैमि हिरण्यकेतनं। देदीप्यमानमुकुटं मणिकुण्डलमण्डितं ध्यायेत् सहस्रकिरणं स्तोत्रमेव मुदीरयेत्। लमिति पञ्चपूजां परिकल्पयामि। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अथ माला प्रारम्भः। ॐ अस्य श्री सूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्य निवारणाय इंद्रजाल महेंद्रजाल रणस्तंभन खड्गस्तंभन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय। सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट् स्वरभूर्भुवोरोमीति दिग्विमोकः अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट् स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट् स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः। बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कः कः किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कः कः किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय। इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवर्लोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवर्लोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि। विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध नैऋत्यद्वारे बन्ध बन्ध वायव्यद्वारे बन्ध बन्ध ईशानद्वारे बन्ध बन्ध अष्टदिक्षु बन्ध बन्ध नवग्रहान् बन्ध बन्ध स्थलग्रहान् बन्ध बन्ध कह कह किरि किरि विवि विवि हल हल कट कट चट चट प्रचट प्रचट स्फुर स्फुर फेल फेल फेड फेड सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तम्भन खड्गस्तम्भन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध दक्षिणद्वारे बन्ध बन्ध पश्चिमद्वारे बन्ध बन्ध उत्तरद्वारे बन्ध बन्ध आग्नेयद्वारे बन्ध बन्ध। नैऋत्यद्वारे बन्ध बन्ध, वायव्यद्वारे बन्ध बन्ध, ईशानद्वारे बन्ध बन्ध, अष्टदिक्षु बन्ध बन्ध, नवग्रहान् बन्ध बन्ध, स्थलग्रहान् बन्ध बन्ध, कः कः, किरि किरि, विवि विवि, हल हल, कट कट, चट चट, प्रचट प्रचट, स्फुर स्फुर, फेल फेल, फेड फेड, सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तंभन खड्गस्तंभन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध, भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्। ॐ अस्य श्रीसूर्यनारायणाय सुदर्शनचक्रपाणिध्वजाय बन्धुपोषणस्वरूपाय सकलदिगमण्डलाय शतकोटिविष्णुभुजङ्गजगदाधराय शौर्यपराक्रमाय नवग्रहघटनाघटनाय स्थलग्रहघटनाघटनाय ग्रहनिर्मूलनाय ॐ ह्रां ह्रीं सर्वभूतप्रेतपिशाचबद्ब्रह्मराक्षस हरणाय अनेकराक्षस स्थलजन्तुखण्डनाय परतन्त्र परवर्म परजपादीन ध्वंसै विध्वंसै अघोरवीर श्री सूर्यनारायणाय आत्मयस्त्र मन्त्रतन्त्र संरक्षणाय मम सकलरोगनिवारणाय मारणशल्योच्चाटनादि सर्वाङ्गक्रियाविच्छेदनाय ॐ भग भग भुग भुग चण्ड प्रचण्ड शौर्य पराक्रमाय बहुलोद्धटनाय पूर्वद्वारे बन्ध बन्ध, दक्षिणद्वारे बन्ध बन्ध, पश्चिमद्वारे बन्ध बन्ध, उत्तरद्वारे बन्ध बन्ध, आग्नेयद्वारे बन्ध बन्ध, नैऋत्यद्वारे बन्ध बन्ध, वायव्यद्वारे बन्ध बन्ध, ईशानद्वारे बन्ध बन्ध, अष्टदिक्षु बन्ध बन्ध, नवग्रहान् बन्ध बन्ध, स्थलग्रहान् बन्ध बन्ध, कः कः, किरि किरि, विवि विवि, हल हल, कट कट, चट चट, प्रचट प्रचट, स्फुर स्फुर, फेल फेल, फेड फेड, सर्वशून्यनिवारणाय इन्द्रजाल महेन्द्रजाल रणस्तंभन खड्गस्तंभन खड्गगाण्डीव विच्छेदनाय आकर्षय अकर्षय गजकर्ण गोकर्ण तर्विद्याद्याः धर्मविद्याः बन्ध बन्ध, भूलोक भुवरलोक सुवरलोक पाताललोक प्रहरणाय ॐ फट् स्वाहा। अस्य सूर्यमाला अस्त्राय फट्। स्वरभूर्भुवोरोमीति दिग्विमोकः। अनेन मया कृतेन श्रीसूर्यनारायणस्रप्यतु परब्रह्मार्पणमस्तु। हरिः ॐ तत्सत्।